ओम श्री गणेशाय नमः। अथ श्री विष्णोरष्टोत्तरशतनामस्तोत्रम्। विष्णुर्ज्येष्ठुर्षट्कारो देवदेवो वृषाकपिः दामोदरो दीनबन्धुरादिदेवोदितेसुतः पुण्डरीकः परमानन्दः परमात्मा परात्परः परशुधारी विश्वात्मा कृष्ण कलिमलापः कौस्तुभोद्भासितो रश्को नरो नारायणो हरिः हरो हरिप्रियः स्वामी वैकुण्ठो विश्वतो मुखः ऋषिकेशो प्रमेयात्मा वाराहो धरणीधरः वामनो वेदवक्ता च वासुदेवः सनातनः रामो विरामो विरजो रावणारी रमापतिः वैकुण्ठवासी वसुमान् धनदो धरणीधरः धर्मेशो धरणीनाथो ध्येयो धर्मभृतांबरः सहस्रशीर्षः पुरुषः सहस्राक्षः सहस्रपात् सर्वगा सर्ववित् सर्वः शरण्यः साधुवल्लभः कौसल्यानन्दनः श्रीमान् रक्षः कुलविनाशनः कौसल्यानन्दनः श्रीमान् रक्षः कुलविनाशकः जगत्कर्ता जगद्धर्ता जगज्जेता जनार्तिः जानकी वल्लभो देवो जय रूपो जलेश्वरः क्षीराब्धिवासी क्षीराब्धि तनया वल्लभस्तथा शेषशायी पन्नगारी वाहनो विष्टरश्रवाः माधवो मधुरानाथो मोहदो मोहनाशनः दैत्यारे पुण्डरीकाक्षो ह्राच्युतो मधुसूदनः सोमसूर्याग्निनयनो नृसिंहो भक्तवत्सलः नित्यो निरामया शुद्धो नरदेवो जगत्प्रभुः हयग्रीवो जितरिपुरपे हयग्रीवो जितरिपुर पेन्द्रो रुक्मिणीपतिः सर्वदेवमया श्रीशा सर्वाधारा सनातनः साम्यः सौम्यप्रदः स्रष्टा विश्वक्सेनो जनार्दनः यशोदातनयो योगी योगशास्त्रपरायणः रुद्रात्मको रुद्रमूर्तिः राघवो मधुसूदनः इति ते कथितं दिव्यं नाम्नामष्टोत्तरं शतम् सर्वपापहरं पुण्यं विष्णोर्मिततेजसः दुःखदरिद्रदौर्भाग्य नाशनं सुखवर्धनं सर्वसम्पत्करं सौम्यं महापातकनाशनं प्रातरुत्थाय विपेन्द्र पठेदेकाग्रमानसः तस्य नश्यन्ति विपदां राशया सिद्धिदमाप्नुयात् विष्णुर्ज्येष्ठुर्षट्कारो देवदेवो वृषाकपिः दामोदरो दीनबन्धुरादिदेवोदितेसुतः पुण्डरीकः परमानन्दः परमात्मा परात्परः परशुधारी विश्वात्मा कृष्ण कलिमलापः कौस्तुभोद्भासितो रश्को नरो नारायणो हरिः हरो हरिप्रियः स्वामी
वैकुण्ठो विश्वतोमुखः ऋषिकेशो प्रमेयात्मा वाराहो धरणीधरः वामनो वेदवक्ता च वासुदेवः सनातनः रामो विरामो विरजो रावणारी रमापतिः वैकुण्ठवासी वसुमान् धनदो धरणीधरः धर्मेशो धरणीनाथो ध्येयो धर्मभृताम्बरः सहस्रशीर्षः पुरुषः सहस्राक्षः सहस्रपात् सर्वगा सर्ववित् सर्वः शरण्यः साधुवल्लभः कौसल्यानन्दनः श्रीमान् रक्षः कुलविनाशनः कौसल्यानन्दनः श्रीमान् रक्षः कुलविनाशकः जगत्कर्ता जगत्धर्ता जगज्जेता जनार्तिः जानकी वल्लभो देवो जय रूपो जलेश्वरः क्षीराब्धिवासी क्षीराब्धि तनया वल्लभस्तथा शेषशायी पन्नगारी वाहनो विष्टरश्रवाः माधवो मधुरानाथो मोहदो मोहनाशनः दैत्यारे पुण्डरीकाक्षो ह्राच्युतो मधुसूदनः सोमसूर्याग्निनयनो नृसिंहो भक्तवत्सलः नित्यो निरामया शुद्धो नरदेवो जगत्प्रभुः हयग्रीवो जितरिपुरपे हयग्रीवो जितरिपुर पेन्द्रो रुक्मिणीपतिः सर्वदेवमया श्रीशा सर्वाधारा सनातनः साम्यः सौम्यप्रदः स्रष्टा विश्वक्सेनो जनार्दनः यशोदातनयो योगी योगशास्त्रपरायणः रुद्रात्मको रुद्रमूर्तिः राघवो मधुसूदनः इति ते कथितं दिव्यं नाम्नामष्टोत्तरं शतम् सर्वपापहरं पुण्यं विष्णोर्मिततेजसः दुःखदरिद्रदौर्भाग्य नाशनं सुखवर्धनं सर्वसम्पत्करं सौम्यं महापातकनाशनं प्रातरुत्थाय विपेन्द्र पठेदेकाग्रमानसः तस्य नश्यन्ति विपदां राशयः सिद्धिदमाप्नुयात् विष्णुर्ज्येष्ठुर्षट्कारो देवदेवो वृषाकपिः दामोदरो दीनबन्धुरादिदेवोदितेसुतः पुण्डरीकः परमानन्दः परमात्मा परात्परः परशुधारी विश्वात्मा कृष्णः कलिमलापः कौस्तुभोद्भासितो रश्को नरो नारायणो हरिः हरो हरप्रियः स्वामी वैकुण्ठो विश्वतोमुखः ऋषिकेशो प्रमेयात्मा वाराहो धरणीधरः वामनो वेदवक्ता च वासुदेवः सनातनः रामो विरामो विरजो रावणारी रमापतिः वैकुण्ठवासी वसुमान् धनदो धरणीधरः धर्मेशो धरणीनाथो ध्येयो धर्मभृताम्बरः सहस्रशीर्षः पुरुषः सहस्राक्षः सहस्रपात् सर्वगा सर्ववित् सर्वः
शरण्यः साधुवल्लभः कौसल्यानन्दनः श्रीमान् रक्षः कुलविनाशनः कौसल्यानन्दनः श्रीमान् रक्षः कुलविनाशकः जगत कर्ता जगत धर्ता जगत जेता जनार्तिः जानकी वल्लभो देवो जय रूपो जलेश्वरः क्षीराब्धिवासी क्षीराब्धि तनया वल्लभस्तथा शेषशायी पन्नगारी वाहनो विष्टरश्रवाः माधवो मधुरानाथो मोहदो मोहनासनः दैत्यारे पुण्डरीकाक्षो ह्राच्युतो मधुसूदनः सोमसूर्याग्निनयनो नृसिंहो भक्तवत्सलः नित्यो निरामया शुद्धो नरदेवो जगत्प्रभुः हयग्रीवो जितरिपुरपे हयग्रीवो जितरिपुर पेन्द्रो रुक्मिणीपतिः सर्वदेवमया श्रीशा सर्वाधारा सनातनः साम्यः सौम्यप्रदः स्रष्टा विश्वक्सेनो जनार्दनः यशोदातनयो योगी योगशास्त्रपरायणः रुद्रात्मको रुद्रमूर्तिः राघवो मधुसूदनः इति ते कथितं दिव्यं नाम्नामष्टोत्तरं शतम् सर्वपापहरं पुण्यं विष्णोर्मिततेजसः दुःखदरिद्रदौर्भाग्य नाशनं सुखवर्धनं सर्वसम्पत्करं सौम्यं महापातकनाशनम् प्रातरुत्थाय विपेन्द्र पठेदेकाग्रमानसः तस्य नश्यन्ति विपदां राशया सिद्धिदमाप्नुयात् विष्णुर्ज्येष्ठुर्षट्कारो देवदेवो वृषाकपिः दामोदरो दीनबन्धुरादिदेवोदितेसुतः पुण्डरीकः परमानन्दः परमात्मा परात्परः परशुधारी विश्वात्मा कृष्णः कलिमलापः कौस्तुभोद्भासितो रश्को नरो नारायणो हरिः हरो हरप्रियः स्वामी वैकुण्ठो विश्वतो मुखः ऋषिकेशो प्रमेयात्मा वाराहो धरणीधरः वामनो वेदवक्ता च वासुदेवः सनातनः रामो विरजो रावणारी रमापतिः वैकुण्ठवासी वसुमान् धनदो धरणीधरः धर्मेशो धरणीनाथो ध्येयो धर्मभृताम्बरः सहस्रशीर्षः पुरुषः सहस्राक्षः सहस्रपात् सर्वगा सर्ववित् सर्वः शरण्यः साधुवल्लभः कौसल्यानन्दनः श्रीमान् रक्षः कुलविनाशनः कौसल्यानन्दनः श्रीमान् रक्षः कुलविनाशकः जगत कर्ता जगत धर्ता जगत जेता जनार्तिः जानकी वल्लभो देवो जय रूपो जलेश्वरः क्षीराब्धिवासी क्षीराब्धि तनया वल्लभस्तथा शेषशायी पन्नगारी वाहनो विष्टरश्रवाः माधवो मधुरानाथो
मोहदो मोहनासनः दैत्यारे पुण्डरीकाक्षो ह्राच्युतो मधुसूदनः सोमसूर्याग्निनयनो निरसिंहो भक्तवत्सलः नित्यो निरामया शुद्धो नरदेवो जगत्प्रभुः हयग्रीवो जितरिपुरपे हयग्रीवो जितरिपुर पेन्द्रो रुक्मिणीपतिः सर्वदेवमया श्रीशा सर्वाधारा सनातनः साम्यः सौम्यप्रदः स्रष्टा विश्वक्सेनो जनार्दनः यशोदातनयो योगी योगशास्त्रपरायणः रुद्रात्मको रुद्रमूर्तिः राघवो मधुसूदनः इति ते कथितं दिव्यं नाम्नामष्टोत्तरं शतम् सर्वपापहरं पुण्यं विष्णोर्मिततेजसः दुःखदरिद्रदौर्भाग्यनाशनं सुखवर्धनं सर्वसम्पत्करं सौम्यं महापातकनाशनं प्रातरुत्थाय विपेन्द्र पठेदेकाग्रमानसः तस्य नश्यन्ति विपदां राशया सिद्धिदमाप्नुयात् विष्णुर्ज्येष्ठुर्षट्कारो देवदेवो वृषाकपिः दामोदरो दीनबन्धुरादिदेवोदितेसुतः पुण्डरीकः परमानन्दः परमात्मा परात्परः परशुधारी विश्वात्मा कृष्ण कलिमलापः कौस्तुभोद्भासितो रसको नरो नारायणो हरिः हरो हरप्रियः स्वामी वैकुण्ठो विश्वतो मुखः ऋषिकेशो प्रमेयात्मा वाराहो धरणीधरः वामनो वेदवक्ता च वासुदेवः सनातनः रामो विरामो विरजो रावणारी रमापतिः वैकुण्ठवासी वसुमान् धनदो धरणीधरः धर्मेशो धरणीनाथो ध्येयो धर्मभृताम्बरः सहस्रशीर्षः पुरुषः सहस्राक्षः सहस्रपात् सर्वगा सर्ववित् सर्वः शरण्यः साधुवल्लभः कौसल्यानन्दनः श्रीमान् रक्षः कुलविनाशनः कौसल्यानन्दनः श्रीमान् रक्षः कुलविनाशकः जगत्कर्ता जगत्धर्ता जगत्जेता जनार्तिः जानकी वल्लभो देवो जय रूपो जलेश्वरः क्षीराब्धिवासी क्षीराब्धि तनया वल्लभस्तथा शेषशायी पन्नगारी वाहनो विष्टरश्रवाः माधवो मधुरानाथो मोहदो मोहनासनः दैत्यारे पुण्डरीकाक्षो ह्राच्युतो मधुसूदनः सोमसूर्याग्निनयनो निरसिंहो भक्तवत्सलः नित्यो निरामया शुद्धो नरदेवो जगत्प्रभुः हयग्रीवो जितरिपुरपे हयग्रीवो जितरिपुर पेन्द्रो रुक्मिणीपतिः सर्वदेवमया श्रीशा सर्वाधारा सनातनः साम्यः सौम्यप्रदः स्रष्टा विश्वक्सेनो जनार्दनः
यशोदातनयो योगी योगशास्त्रपरायणः रुद्रात्मको रुद्रमूर्तिः राघवो मधुसूदनः इति ते कथितं दिव्यं नाम्नामष्टोत्तरं शतम् सर्वपापहरं पुण्यं विष्णोर्मिततेजसः दुःखदरिद्रदौर्भाग्यनाशनं सुखवर्धनं सर्वसम्पत्करं सौम्यं महापातकनाशनं प्रातरुत्थाय विपेन्द्र पठेदेकाग्रमानसः तस्य नश्यन्ति विपदां राशया सिद्धिदमाप्नुयात्